लक्ष्मीनरसिंहाभ्यामिदं नमः। ॐ तं वीरं महाविष्णुं वरदं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्योर्मृत्युं भीषणं भद्रं मृत्योर्मृत्युं स्वाहा। इदं लक्ष्मीनरसिंहाभ्यामिदं नमः। ॐ तं वीरं महाविष्णुं वरदं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहम् स्वाहा। इदं लक्ष्मीनरसिंहाभ्यामिदं नमः। ॐ तं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहम् स्वाहा। इदं लक्ष्मीनरसिंहाभ्यामिदं नमः। ॐ स्वाहा नमो विष्णवे नमः। ॐ स्वाहा नमच्युताय नमः। ॐ स्वाहा नमनारायणाय नमः। ॐ भूर्भुवः स्वाहा नमनन्ताय नमः। अथ वास्तु महाभागवत चारु आहुति। Sweet rice that was offered to Lord Ananta, that will be offered to Vastu Purusha Nimitta. There are 53 ahutis and there will be quick offerings. Doing okay? Doing okay? You need to stand? No. You okay? ॐ महाभागवताय वासुपुरुषाय स्वाहा। भागवताय वासुपुरुषाय स्वाहा। नमो वासुपुरुषाय नमः। ॐ महाभागवताय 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 वासुपुरुषाय स्वाहा। ॐ महाभागवताय वासुपुरुषाय स्वाहा। नमो वासुपुरुषाय नमः। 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 ॐ महाभागवताय वासुपुरुषाय स्वाहा। ॐ महाभागवताय वासुपुरुषाय स्वाहा। नमो वासुपुरुषाय नमः। ॐ महाभागवताय वासुपुरुषाय स्वाहा। नमो वासुपुरुषाय नमः। ॐ महाभागवताय वासुपुरुषाय स्वाहा। नमो वासुपुरुषाय नमः। ॐ महाभागवताय वासुपुरुषाय। वास्तुपुरुषाय स्वाहा वास्तुपुरुषाय नमः।